गुरुभ्यो नमः। ॐ गं गणपतये नमः। ॐ सं सरस्वत्यै नमः। ओंकारപ്പൊरुळं जगज्जननि निन्पादं स्मरिच्चन्वहं शङ्काहीनमुरच्चिडं सविनयं सत्यं परं धीमहि। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम्। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताया पतये नमः। संसारसागरे मग्नं दीनं मां करुणानिधे कर्मग्राहगृहीतङ्गं मामुद्धर भवर्णवाद्। श्रीमद्वाल्मीकि रामायण पारायणं सुन्दरकाण्डम् 53 सर्गं पावकशैत्यम्। तस्य तद्वचनं श्रुत्वा दशग्रीवो महात्मना देशकालहितं वाक्यं भ्रातरुत्तरमब्रवीत्। सम्यगुक्तं हि भवता दूत अवध्या विगर्हिता अवश्यं तु वधादन्यक्रियतामस्य निग्रह। कपीनां किल लाङ्गूलमिष्टं भवति भूषणं तदस्य दीप्यतं शीघ्रं तेन दग्धेन गच्छतु। ततः पश्यद्विमं दीनमङ्गवैरूप्यकर्षितं समित्रज्ञादयः सर्वे बान्धवा ससुहृज्जना। आज्ञापयद्राक्षसेन्द्र पुरं सर्वसचत्वरं लाङ्गूलेन प्रदीप्तेन रक्षोभिः परिणीयताम्। तस्य तद्वचनं श्रुत्वा राक्षसा कोपकर्कशा वेष्टयन्ति स्म लाङ्गूलं जीर्णैकार्पासकैः पटैः संवेष्ट्यमाने लाङ्गूले व्यवर्धत महाकपि। शुष्कमिन्धनमासाद्य वनेष्विव हुताशन तैलेन परिषिच्याथ तेऽग्निं तत्रावपातयन्। लाङ्गूलेन प्रदीप्तेन राक्षसं अपातयत्। लाङ्गूलं सम्प्रदीप्तं तद्दृष्ट्वा तस्य हनूमत सह स्त्रीबालवृद्धश्च जग्मुप्रीता निशाचरा। स भूय सङ्गतैः क्रूरैराक्षसैर्हरिसत्तम निबद्धः कृतवन्वीरस्तत्कालसदृशीं मतिं। कामं खलु मे शक्ता निबद्धस्यापि राक्षसा छित्त्वा वाशन् समुत्पत्य हन्यामहमिमान् पुनः। यदि भर्तृहितार्थाय चरन्तं भर्तृशासनात् बध्नन्त्येते दुरात्मानो न तु मे निष्कृतिः कृता। सर्वेषामेव पर्याप्तो राक्षसानामहं युधि रामस्य कितु प्रीत्यर्थं विषहिष्येऽहमीदृशम्। लङ्काचारयितव्या वै पुनरेव भवेदिति रात्रौ न हि सुदृष्टा मे दुर्गकर्मविधानत। अवश्यमेव द्रष्टव्या मया लङ्का निशाक्षये कामं बन्धैश्च मे भूय प्रच्छस्योद्दीपनेन च। पीडां कुर्वन्ति रक्षांसि न मेऽस्ति मनसः श्रमः। ततस्ते संवृताकारं सत्त्ववन्तं महाकपिं। परिगृह्य ययुर्हृष्टा राक्षसा कपिकुञ्जरं शङ्खभेरीनिनादैश्च घोषयन्तः स्वकर्मभिः राक्षसा क्रूरकर्माणश्चारयन्ति स्म तं पुरीम्। अन्वीयमानो रक्षोभिर्ययो सुखमरिन्दनं हनूमश्चारयामास राक्षसानां महापुरीम्। अथ पश्यद्विमानानि विचित्राणि महाकपि संवृतन् भूमिभागंश्च सुविभक्तश्च चत्वरन् वीधीश्च गृहसम्बाधा कपि शृङ्गाटकानि च तथा रथ्योपरथ्यश्च तथैव च गृहं धरन् गृहंश्च मेघसङ्काशन् ददर्श पवनमज चत्वरेषु चतुष्केषु राजमार्गे तथैव च घोषयन्ति कपिं सर्वे चार इत्येव राक्षसा स्त्रीबालवृद्धा निर्जग्मुस्तत्र तत्र कुतूहलात् तं प्रदीपितलाङ्गूलं कि ददर्क्षवदीप्यमाने ततस्तस्य लाङ्गूलग्रे हनूमत राक्षस्यस्त विरूपाक्ष्यशंसुर्देव्यस्तदप्रियं यस्त्वया कृतसंवादसीते ताम्रमुखः कपि लाङ्गूलेन प्रदीप्तेन स एष परिणीयते। श्रुत्वा तद्वचनं क्रूरमात्मापहरणोपमं वैदेही शोकसन्तप्ता हुताशनमुपागमत्। मङ्गलाभिमुखी तस्य सा तदासीन्महाकपे उपतस्ते विशालाक्षी प्रयतः व्यवाहनं यद्यस्ति पतिशुश्रूषा यद्यस्ति चरितं तप यदि वास्त्येकपत्नीत्वं शीतो भव हनूमत यदि कश्चिदनुक्रोशस्तस्य मय्यस्ति धीमत यदि वा भाग्यशेषो मे शीतो भव हनूमत यदि मां वृत्तसम्पन्नं तत्समागमलालसं स विजानाति धर्मात्मा शीतो भव हनूमत यदि मां तारयेदर्यसुग्रीवसत्यसङ्गर अस्मद्दुःखम्बुसंरोधश्चितो भव हनूमत। ततस्तीक्ष्णार्चिरव्यग्र प्रदक्षिणशिखोऽनलः जज्ज्वालमृगशाभाक्ष्यं शंसन्निव शिवं कपे हनूमज्जनकश्चापि पुश्चानलयुधो नल ववौ स्वास्थ्यकरो देव्या प्रालेयानिलशीतला दह्यमाने चलाङ्गूले चिन्तयामास वानरा प्रदीप्तोऽग्निरयं कस्मान् न मां दहति सर्वदा दृश्यते च महाज्वालो न करोति च मे रुजः शिशिरस्येव सम्पातो लाङ्गूलाग्रे प्रतिष्ठिता अथवा तदिदं व्यक्तं यद्दृष्टं प्लवता मया रामप्रभावादाश्चर्यं पर्वतः सरितं पदै यदि तावत्समुद्रस्य मैनाकस्य च धीमता रामार्थं सम्भ्रमस्तादृक्किमग्निर्न करिष्यति सीतायाश्चानुशंस्येन तेजसा राघवस्य च पितृश्च मम सख्येन न मां दहति पावक भूयः स चिन्तयामास मुहूर्तं कपिकुञ्जर उत्पपाताथ वेगेन ननाद च महाकपि पुरद्वारं ततः श्रीमन् शैलशृङ्गामिवोन्नतं विभक्तरक्षः सम्बाधमाससादानिलात्मज स भूत्वा शैलसङ्काशः क्षणेन पुनरल्मवन् ह्रस्ततं परमं प्राप्तो बन्धनन्यवशादयद्। विमुक्त ततश्चाभवः श्रीमान् पुनः पर्वतसन्निभ वीक्षमाणश्च ददृशे परिखं तोरणाश्रितं सतं गृह्य महाबाहु कालाय सपरिष्कृतं रक्षिणस्तान् पुनः सर्वान् सूदयामास मारुति। सतान्निहत्वा रणचण्डविक्रमः समीक्षमाणः पुनरेव लङ्कां प्रदीप्तलाङ्गूलकृतार्चिमाली प्रकाशतादित्य इवार्चिमाली। इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे पावकशैत्यं नाम 53 सर्ग। राम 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 राम।